वैनं प्रणजति ब्राह्मण ऋषेयमुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिदैवैनं देवताभिरुद्धरति यावतीर्वै देवताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्या नाश्लीलङ्कीर्तये एता एव देवता प्रीणाति पर्याप्या अनन्तरागाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वस्य सर्वस्यै सर्वमेव तेनाप्नोति सर्वं जयति शतैरेव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुर्मरुतयेन वर्धयन्ति शतमेनमेन शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः।